श्रीकृष्ण अस्तोत्तरशतनामस्तोत्रम् श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभरो यशोदा वत्सलोहरिः चतुर्भुजात्तचक्रासी गदाशङ्खाद्युदायुधः देवकीनन्दनश्रीसो नन्दगोपप्रियात्मजः यमुनावेकसंहारी बलभद्रप्रियानुजः पूतनाजीवितहरः शकटासुरभञ्जनः सच्चिदानन्दविग्रहः नवनीतविलिप्ताङ्गो नवनीतनटोनगः नवनीतनवाहरो मुचिकुन्दप्रसादकः षोडशस्त्रिसहस्रेशः त्रिभङ्गी मधुराकृतिः सुखवागमृताब्दीन्दुः गोविन्दो योगिनां पतिः वत्सवाटचरोऽनन्तो धेनुकासुरभञ्जनः त्रिणीकृतत्रिणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालस्यामलाकृतिः गोपगोपीश्वरो योगी कोटिसूर्यसमप्रभः इलापतिः परञ्ज्योतिः यादवेन्द्रो यदूद्वः प्रणमालीपीतवासाः पारिजातावहारकः गोवर्धनाचलोद्धर्ता गोपालः सर्वपालकः अजो निरञ्जनः कामजनकः कञ्जलोचनः का मधुहा मधुरानाथोद्वारकानायको मली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः शमन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्ब्रधरो मायीपरमपूरुषः मुष्टिकासुरचाणूरा मल्लयुद्धविशारदः संसारवैरी कंसारिः मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपालशिरच्छेत्ता दुर्योधनकुलान्तकः विदुराक्रोरवरदो विश्वरूपप्रदर्शकः सत्यवाक्सच्यसङ्कल्पः सच्चभामा सच्च रतोजयी सुभद्रापूर्वजो विष्णुः भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुनादविशारदः वृषभासुरविध्वंसी बाणासुरकरान्तकः युधिष्ठिरप्रतिष्ठात्ता बर्हिबर्हावतंसकः पाद्धसारधिरव्यक्तो गीतामृतमहोदधिः कालीयफणिमाणिक्या रञ्जितश्री पदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशकः नारायणः परं ब्रह्मा पन्नगासनवाहनः जलक्रीडासमासक्ता गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थपादो वेदवेद्यो दयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः एवं श्रीकृष्णदेवस्यान्नाम्नामष्टोत्तरं शतं कृष्णनामामृतं नामा, नामा परमानन्दकारकम् अच्युपद्रवदोषघ्नं परमायुष्यवर्धनम्